दुर्वासः सुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितरदेवतां शजानाम् शापेन प्रथितजरेथ निर्जरेन्द्रे देवेष्यप्यसुरजितेषु निष्प्रभेषु शर्वाद्यः कमलजमेत्य सर्वदेवा निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवति दानवैः सुरौघे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ आधाय द्रुतमथवासु किं वरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यधिततमेषु तत्प्रियैषी प्राणैषिः कमठतनुं कठोरपृष्ठाम् वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेध उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधुर्दृढमिह सम्मदेन सर्वे आविश्य द्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्र न्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोद दुद्भ्रान्ता नुनुवुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किरदेव वारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुमिति नक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात्।